ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टो यमानोऽप्यो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र ओः पुयञ्जपरे इति सूत्रस्य अन्यानि अपि उदाहरणानि अस्माभिः दृष्टानि। तत्र मूङ् धातोः सर्वेषु लकारेषु रूपाणि दृष्टानि, किञ्च लुङि विशेषः अमीववत् इति। यु इत्येतस्य अयीयवत्, रु इत्येतस्य अरीरवत्, लूञ इत्येतस्य अलीलवत्, जु इति सौत्रस्य च धातोः अजीजवत् इति एतानि उदाहरणानि दृष्टानि। अत्र सर्वत्रापि ओः पुयञ्जपरे इत्यनेन अभ्यासोकारस्य इत्थम् अस्माभिः दृष्टं। सर्वत्रापि दीर्घो लघोः इत्यनेन दीर्घप्रवृत्तौ इमानि रूपाणि साधितानि। ततश्च स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीनां वा इति इदम् अग्रिमं सूत्रम् अस्माभिः पठितुम् आरब्धम्। अस्य सूत्रस्य अर्थः दृष्टः यत् स्रवत्यादीनाम् येषाम् अभ्यास उकारस्य इत्थं वा स्यात् सनि अवर्णपरे धात्वक्षरे परे इति। अतः असिस्रवत् असुस्रवत् इति सृ धातोः इमानि रूपाणि साधितानि। ततः श्रु इति धातुः श्रवणार्थकः यः, तस्यापि व्याख्यायाम् अशिश्रवत् अशुश्रवत् इति रूपद्वयम् उक्तं। किञ्च सूत्रे गृहीतेषु धातुषु आद्ययोः द्वयोः धात्वोः तत्र अस्माभिः रूपाणि उक्तानि। इदं सूत्रं पठ्यमानम् अस्ति। तत्र नाम अस्य सूत्रस्य उदाहरणानि पठ्यमानानि सन्ति। सूत्रस्य अर्थः इत्यादिकं तु अस्माभिः गते पाठे दृष्ट एव। किञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्: स्रवति शृणोति अपर इत्यनुवर्तते न तु पुयञ्जि इति। पवर्गजकारयोरसम्भवात् स्रवत्यादौ यणः सत्त्वेऽपि अव्यभिचारात् तदाह अवर्णपरे धात्वक्षर इति। अक्षरशब्दो वर्णपरः असिस्रवत् असुस्रवदिति द्विहल्व्यवधानेन लघुवर्गत्वाभावान्न सन्वत्वमिति भावः। अशिश्रवत् अशुश्रवत् इति एतावत् पर्यन्तः व्याख्याभागः पठितः। एतावान् विशेषः अस्माकं गते पाठे प्रवृत्तः। अयं चुरादिप्रकरणस्य णिच् प्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः प्रवृत्तः अभूत्। अधुना तावत् णिच् प्रकरणस्यास्य अस्मत्क्रमे तृतीयः पाठः आरब्धो भवति। तत्र वयम् अग्रे पश्यामः। स्रवति शृणोति अग्रिमं धातुं यदि पश्यामः तर्हि द्रुधातुः अस्ति। गते पाठे द्रुधातोः लटिरूपाणि उक्तानि आसन् अस्माभिः इति स्मरामि। इदानीं लिट आरभ्य रूपाणि वक्तव्यानि सन्ति। ततः लुङि विशेषः वक्तव्यः वर्तते। ततः वयम् अग्रिमं धातुं गृहीष्यामः। तत्र लटि परस्मैपदपक्षे
द्रावयाञ्चकार अपि च द्रु इति अयं धातुः अस्माभिः विविधेषु गणेषु भवादौ दिवादौ अपि च तुदादौ पठितः इत्यपि उक्तमासीत् पूर्वपाठे अस्माभिः। अस्तु, तत्र लिटि परस्मैपदपक्षे द्रावयाञ्चकार द्रावयाञ्चक्रतुः द्रावयाञ्चक्रुः द्रावयाञ्चकर्थ द्रावयाञ्चक्रतुः द्रावयाञ्चक्र द्रावयाञ्चकार द्रावयाञ्चकर द्रावयाञ्चकृव द्रावयाञ्चकृम भूलिटि द्रावयां बभूव द्रावयां बभूवतुः द्रावयां बभूवुः द्रावयां बभूविथ द्रावयां बभूवतुः द्रावयां बभूव द्रावयां बभूव द्रावयां बभूविव द्रावयां बभूविम असिलिटि द्रावयामास द्रावयामासतुः द्रावयामासुः द्रावयामासिथ द्रावयामासतुः द्रावयामास द्रावयामास द्रावयामासिव द्रावयामासिम लुटि परस्मैपदपक्षे द्रावयिता द्रावयितारौ द्रावयितारः द्रावयितासि द्रावयितास्थः द्रावयितास्था द्रावयितास्मि द्रावयितास्वः द्रावयितास्मः आत्मनेपदपक्षे द्रावयिता द्रावयितारौ द्रावयितारः द्रावयितासे द्रावयितासाथे द्रावयिताध्वे द्रावयिताहे द्रावयितास्वहे द्रावयितास्महे लृटि परस्मैपदपक्षे द्रावयिष्यति द्रावयिष्यतः द्रावयिष्यन्ति द्रावयिष्यसि द्रावयिष्यथः द्रावयिष्यथ द्रावयिष्यामि द्रावयिष्यावः द्रावयिष्यामः आत्मनेपदपक्षे द्रावयिष्यते द्रावयिष्येते द्रावयिष्यन्ते द्रावयिष्यसे द्रावयिष्येथे द्रावयिष्यध्वे द्रावयिष्ये द्रावयिष्यावहे द्रावयिष्यामहे लोटि परस्मैपदपक्षे द्रावयतु द्रावयतात् द्रावयतां द्रावयन्तु द्रावय द्रावयतात् द्रावयतं द्रावयत द्रावयाणि द्रावयाव द्रावयाम आत्मनेपदपक्षे द्रावयतां द्रावयेतां द्रावयन्तां द्रावयस्व द्रावयेथां द्रावयध्वं द्रावयै द्रावयावहै द्रावयामहै ततः लङि परस्मैपदपक्षे अद्रावयत् अद्रावयताम् अद्रावयन् अद्रावयः अद्रावयतम् अद्रावयत अद्रावयम् अद्रावयाव अद्रावयाम आत्मनेपदपक्षे अद्रावयता अद्रावयेताम् अद्रावयन्त अद्रावयथाः अद्रावयेथाम् अद्रावयध्वम् अद्रावये अद्रावयावहि अद्रावयामहि विधिलिङ्गि परस्मैपदपक्षे द्रावये द्रावयेतां द्रावयेयुः द्रावयेः द्रावयेतं द्रावयेत द्रावयेयं द्रावयेव द्रावयेम आत्मनेपदपक्षे द्रावयेत द्रावयेयातां द्रावयेरन् द्रावयेथाः द्रावयेयाथां द्रावयेध्वं द्रावयेया द्रावयेवहि द्रावयेमहि लुङि परस्मैपदपक्षे आशीलिङ्गि परस्मैपदपक्षे द्राव्या द्राव्यास्तां द्राव्यासुः द्राव्याः द्राव्यास्तं द्राव्यास्त द्राव्यासं द्राव्यास्व द्राव्यास्म आत्मनेपदपक्षे द्रावयीषीष्ट द्रावयीषीयास्तां द्रावयीषीरन् द्रावयीषीष्ठाः द्रावयीषीयास्थां द्रावयीषीध्वं द्रावयीषीय द्रावयीषीवहि द्रावयीषीमहि समीचीनम्। इदानीम् अग्रे तत्र अदुद्रवत् एतावत् पर्यन्तं प्रक्रिया पूर्ववदेव अत्र स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीनां वा इत्यनेन सूत्रेण इत्थम् अभ्यासस्य इत्थं विकल्पेन भवति। अतः परस्मैपदपक्षे इत्थपक्षरूपाणि वदामः। अधिद्रवत् अधिद्रवताम् अधिद्रवन् अधिद्रवः अधिद्रवतम् अधिद्रवता अधिद्रवम् अधिद्रवाव अधिद्रवाम आत्मनेपदपक्षे नैव इत्त्वाभावपक्षे परस्मैपदे एव अदुद्रवत् अदुद्रवताम् अदुद्रवन् अदुद्रवः अदुद्रवतम् अदुद्रवता अदुद्रवम् अदुद्रवाव अदुद्रवाम ततः आत्मनेपदपक्षे इत्त्वपक्षे च अधिद्रवता अधिद्रवेताम् अधिद्रवन्ता अधिद्रवथाः अधिद्रवेथाम् अधिद्रवध्वम् अधिद्रवे अधिद्रवावहि अधिद्रवामहि ततः आत्मनेपदपक्षे एव उत्तुपक्षे नाम इत्त्वा भावपक्षे वा
अदुद्रवता अदुद्रवेताम् अदुद्रवन्ता अदुद्रवधाः अदुद्रवेधाम् अदुद्रवध्वम् अदुद्रवे अदुद्रवावहि अदुद्रवामहि। ततः लृङि परस्मैपदपक्षे अद्रावयिष्यत् अद्रावयिष्यताम् अद्रावयिष्यन् अद्रावयिष्यः अद्रावयिष्यतम् अद्रावयिष्यता अद्रावयिष्यन् अद्रावयिष्याव अद्रावयिष्याम। आत्मनेपदपक्षे अद्रावयिष्यता अद्रावयिष्येताम् अद्रावयिष्यन्ता अद्रावयिष्यथाः अद्रावयिष्येथाम् अद्रावयिष्यध्वम् अद्रावयिष्ये अद्रावयिष्यावहि अद्रावयिष्यामहि इति अत्र रूपाणि भवन्ति। अग्रे तत्र सूत्रे यः धातुः दृश्यते सः वर्तते प्रु इति, नाम प्रवत् इति ष्टिपाखरुनिर्देशः कृतः वर्तते। अतः प्रु इति धातुः भवति। आम्, अयं धातुः पूर्वं भ्वादौ पठितः वर्तते, गत्यर्थकः। समीचीनम्। अत्र णिचि वृद्धौ आवादेशे च प्रावि इति धातुः भवति। अस्य लटिपरस्मैपदपक्षे प्रावयति प्रावयतः प्रावयन्ति प्रावयसि प्रावयथः प्रावयथ प्रावयामि प्रावयावः प्रावयामः। आत्मनेपदपक्षे प्रावयते प्रावयेते प्रावयन्ते प्रावयसे प्रावयेथे प्रावयध्वे प्रावये प्रावयावहे प्रावयामहे। ततः लिटिपरस्मैपदपक्षे प्रावयाञ्चकार प्रावयाञ्चकृतुः प्रावयाञ्चक्रुः प्रावयाञ्चकर्थ प्रावयाञ्चकृतुः प्रावयाञ्चक्र प्रावयाञ्चकार प्रावयाञ्चकर प्रावयाञ्चकृप प्रावयाञ्चकृम। भुविलिटि प्रावयां बभूव प्रावयां बभूवतुः प्रावयां बभूवुः प्रावयां बभूविध प्रावयां बभूवथुः प्रावयां बभूव प्रावयां बभूव प्रावयां बभूविव प्रावयां बभूविम। असिलिटि प्रावयामास प्रावयामासतुः प्रावयामासुः प्रावयामासिथ प्रावयामासथुः प्रावयामास प्रावयामास प्रावयामासिव प्रावयामासिम। आत्मनेपदपक्षे प्रावयाञ्चक्रे प्रावयाञ्चक्राते प्रावयाञ्चक्रिरे प्रावयाञ्चकृषे प्रावयाञ्चक्राथे प्रावयाञ्चकृड्भे प्रावयाञ्चक्रे प्रावयाञ्चकृवहे प्रावयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे प्रावयिता प्रावयितारौ प्रावयितारः प्रावयितासि प्रावयितास्थः प्रावयितास्था प्रावयितास्मि प्रावयितास्वः प्रावयितास्मः। आत्मनेपदपक्षे प्रावयिता प्रावयितारौ प्रावयितारः प्रावयितासे प्रावयितासाथे प्रावयिताभ्ये प्रावयिताहे प्रावयितास्वहे प्रावयितास्महे। ततः लृटिपरस्मैपदपक्षे प्रावयिष्यति प्रावयिष्यतः प्रावयिष्यन्ति प्रावयिष्यसि प्रावयिष्यथः प्रावयिष्यथ प्रावयिष्यामि प्रावयिष्यावः प्रावयिष्यामः। आत्मनेपदपक्षे प्रावयिष्यते प्रावयिष्येते प्रावयिष्यन्ते प्रावयिष्यसे प्रावयिष्येथे प्रावयिष्यध्वे प्रावयिष्ये प्रावयिष्यावहे प्रावयिष्यामहे। लोटिपरस्मैपदपक्षे प्रावयतु प्रावयतात् प्रावयतां प्रावयन्तु प्रावय प्रावयतात् प्रावयतं प्रावयत प्रावयाणि प्रावयाव प्रावयाम। आत्मनेपदपक्षे प्रावयतां प्रावयेतां प्रावयन्तां प्रावयस्व प्रावयेथां प्रावयध्वं प्रावयै प्रावयावहै प्रावयामहै। लङि परस्मैपदपक्षे अप्रावयत् अप्रावयताम् अप्रावयन् अप्रावयः अप्रावयतम् अप्रावयत अप्रावयम् अप्रावयाव अप्रावयाम। आत्मनेपदपक्षे अप्रावयत अप्रावयेताम् अप्रावयन्त अप्रावयथाः अप्रावयेथाम् अप्रावयध्वम् अप्रावये अप्रावयावहि अप्रावयामहे। ततः विधिलिङि परस्मैपदपक्षे प्रावयेत् प्रावयेतां प्रावयेयुः प्रावयेः प्रावयेतं प्रावयेत प्रावयेयं प्रावयेव प्रावयेम। आत्मनेपदपक्षे प्रावयेत प्रावयेयातां प्रावयेरन् प्रावयेथाः प्रावयेयाथां प्रावयेध्वं प्रावयेय प्रावयेवहि प्रावयेमहि। ततः आशीलिङि परस्मैपदपक्षे प्राव्यात् प्राव्यास्तां प्राव्यासुः प्राव्याः प्राव्यास्तं प्राव्यास्ता प्राव्यासं प्राव्यास्व प्राव्यास्म। आत्मनेपदपक्षे प्रावयिषीष्ट प्रावयिषीयास्तां प्रावयिषीरन् प्रावयिषीष्ठाः प्रावयिषीयास्थां प्रावयिषीध्वं प्रावयिषीय प्रावयिषीवहि प्रावयिषीमहि। ततः लुङि रूपद्वयं कथयति व्याख्याता अपिप्रवत् अपुप्रवत् इति। तत्र अपिप्रवत् इति
प्रकृतसूत्रेण स्रवति शृणोति इत्यादिना इत्वपक्षे रूपं भवति। तदभावपक्षे अपुप्रवत् इति रूपं भवति। आदौ परस्मैपदपक्षे उभयथापि रूपाणि वदामः, ततः आत्मनेपदपक्षे उभयथापि रूपाणि वदामः। तत्र परस्मैपदे इत्वपक्षे अपिप्रवत् अपिप्रवताम् अपिप्रवन् अपिप्रवः अपिप्रवतम् अपिप्रवता अपिप्रवम् अपिप्रवाव अपिप्रवाम। उत्वपक्षे अपुप्रवत् अपुप्रवताम् अपुप्रवन् अपुप्रवः अपुप्रवतम् अपुप्रवता अपुप्रवम् अपुप्रवाव अपुप्रवाम। आत्मनेपदे इत्वपक्षे अपिप्रवता अपिप्रवेताम् नैव सत्यम् अपिप्रवता अपिप्रवेताम् अपिप्रवन्ता अपिप्रवधाः अपिप्रवेधाम् अपिप्रवध्वम् अपिप्रवे अपिप्रवावहि अपिप्रवामहि। ततः आत्मनेपदपक्षे क्षन्तव्यः उत्वपक्षे अपुप्रवता अपुप्रवेताम् अपुप्रवन्ता अपुप्रवधाः अपुप्रवेधाम् अपुप्रवध्वम् अपुप्रवे अपुप्रवावहि अपुप्रवामहि। ततः लृङि परस्मैपदपक्षे अप्रावयिष्यत् अप्रावयिष्यताम् अप्रावयिष्यन् अप्रावयिष्यः अप्रावयिष्यतम् अप्रावयिष्यता अप्रावयिष्यम् अप्रावयिष्याव अप्रावयिष्याम। आत्मनेपदपक्षे अप्रावयिष्यता अप्रावयिष्येताम् अप्रावयिष्यन्ता अप्रावयिष्यथाः अप्रावयिष्येथाम् अप्रावयिष्यध्वम् अप्रावयिष्ये अप्रावयिष्यावहि अप्रावयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे स्रवति शृणोति द्रवति प्रवति प्लवति इति दृश्यते खलु। कोऽर्थः प्लवति इति चेत् तत्र प्लुङ् इति धातुः भवति। गत्यर्थकः एव एष धातुः वर्तते। भुवादिगणे अस्माभिः एषः पठितः धातुः। अत्र णिचि वृद्धौ च सत्यां प्लावि इति धातुः सिद्ध्यति। अस्य लटिपरस्मैपदपक्षे प्लावयति प्लावयतः प्लावयन्ति प्लावयसि प्लावयथः प्लावयथ प्लावयामि प्लावयावः प्लावयामः। आत्मनेपदपक्षे प्लावयते प्लावयते प्लावयन्ते प्लावयसे प्लावयेथे प्लावयध्वे प्लावये प्लावयावहे प्लावयामहे। ततः लिटिपरस्मैपदपक्षे प्लावयाञ्चकार प्लावयाञ्चक्रतुः प्लावयाञ्चक्रुः प्लावयाञ्चक्रतः प्लावयाञ्चक्रतुः प्लावयाञ्चक्र प्लावयाञ्चकार प्लावयाञ्चकर प्लावयाञ्चकृव प्लावयाञ्चकृम। भुवि लिटि प्लावयां बभूव प्लावयां बभूवतुः प्लावयां बभूवुः प्लावयां बभूविथ प्लावयां बभूवथुः प्लावयां बभूव प्लावयां बभूव प्लावयां बभूविव प्लावयां बभूविम। असि लिटि प्लावयामास प्लावयामासतुः प्लावयामासुः प्लावयामासिथ प्लावयामासथुः प्लावयामास प्लावयामास प्लावयामासिव प्लावयामासिम। आत्मनेपदपक्षे प्लावयाञ्चक्रे प्लावयाञ्चक्राते प्लावयाञ्चक्रिरे प्लावयाञ्चकृषे प्लावयाञ्चक्राथे प्लावयाञ्चक्रिढ्वे प्लावयाञ्चक्रे प्लावयाञ्चकृवहे प्लावयाञ्चकृमहे। ततः तत्र लुटिपरस्मैपदपक्षे प्लावयिता प्लावयितारौ प्लावयितारः प्लावयितासि प्लावयितास्थः प्लावयितास्थ प्लावयितास्मि प्लावयितास्वः प्लावयितास्मः। आत्मनेपदपक्षे प्लावयिता प्लावयितारौ प्लावयितारः प्लावयितासे प्लावयितासाथे प्लावयिताद्वे प्लावयिताहे प्लावयितास्वहे प्लावयितास्महे। ततः लृटिपरस्मैपदपक्षे प्लावयिष्यति प्लावयिष्यतः प्लावयिष्यन्ति प्लावयिष्यसि प्लावयिष्यत्थः प्लावयिष्यथ प्लावयिष्यामि प्लावयिष्यावः प्लावयिष्यामः। आत्मनेपदपक्षे प्लावयिष्यते प्लावयिष्येते प्लावयिष्यन्ते प्लावयिष्यसे प्लावयिष्येथे प्लावयिष्यध्वे प्लावयिष्ये प्लावयिष्यावहे प्लावयिष्यामहे। लोटिपरस्मैपदपक्षे प्लावयतु प्लावयतात् प्लावयतां प्लावयन्तु प्लावय प्लावयतात् प्लावयतं प्लावयत प्लावयानि प्लावयाव प्लावयाम। आत्मनेपदपक्षे प्लावयतां प्लावयेतां प्लावयन्तां प्लावयस्व प्लावयेथां प्लावयध्वं प्लावयै प्लावयावहै प्लावयामहे। लङि परस्मैपदपक्षे अप्लावयत् अप्लावयताम् अप्लावयन् अप्लावयः अप्लावयतम् अप्लावयत अप्लावयम् अप्लावयाव अप्लावयाम। आत्मनेपदपक्षे
अप्लावयता अप्लावयेताम् अप्लावयन्ता अप्लावयथाः अप्लावयेथाम् अप्लावयध्वम् अप्लावये अप्लावयावहि अप्लावयामहि विधिलिङ्गे परस्मैपदपक्षे प्लावयेत् प्लावयेतां प्लावयेयुः प्लावयेः प्लावयेतं प्लावयेत प्लावयेयं प्लावयेव प्लावयेम आत्मनेपदपक्षे प्लावयेता प्लावयेयातां प्लावयेरन् प्लावयेथाः प्लावयेयाथां प्लावयेध्वं प्लावयेय प्लावयेवहि प्लावयेमहि आशीलिङ्गे परस्मैपदपक्षे प्लाव्यात् प्लाव्यास्तां प्लाव्यासुः प्लाव्याः प्लाव्यास्तं प्लाव्यास्त प्लाव्यासं प्लाव्यास्व प्लाव्यास्म आत्मनेपदपक्षे प्लावयिषीष्ट प्लावयिषीयास्तां प्लावयिषीरन् प्लावयिषीष्ठाः प्लावयिषीयास्थां प्लावयिषीध्वं प्लावयिषीय प्लावयिषीवहि प्लावयिषीमहि तत्र लुङि रूपद्वयं व्याख्याता कथयति अपिप्लवत् अपुप्लवत् इति अत्र परस्मैपदे इत्थपक्षरूपाणि वदामः अपिप्लवत् अपिप्लवताम् अपिप्लवन् अपिप्लवः अपिप्लवतम् अपिप्लवता अपिप्लवम् अपिप्लवाव अपिप्लवाम ततः इत्वाभावपक्षे अपुप्लवत् अपुप्लवताम् अपुप्लवन् अपुप्लवः अपुप्लवतम् अपुप्लवता अपुप्लवम् अपुप्लवाव अपुप्लवाम ततः आत्मनेपदपक्षे इत्वपक्षे च अपिप्लवता अपिप्लवेताम् अपिप्लवन्ता अपिप्लवथाः अपिप्लवेथाम् अपिप्लवध्वम् अपिप्लवे अपिप्लवावहि अपिप्लवामहि आत्मनेपदपक्षे अपुप्लवता अपुप्लवेताम् अपुप्लवन्ता अपुप्लवथाः अपुप्लवेथाम् अपुप्लवध्वम् अपुप्लवे अपुप्लवावहि अपुप्लवामहि ततः लृङि परस्मैपदपक्षे अप्लावयिष्यत् अप्लावयिष्यताम् अप्लावयिष्यन् अप्लावयिष्यः अप्लावयिष्यतम् अप्लावयिष्यता अप्लावयिष्यम् अप्लावयिष्याव अप्लावयिष्याम आत्मनेपदपक्षे अप्लावयिष्यता अप्लावयिष्येताम् अप्लावयिष्यन्ता अप्लावयिष्यथाः अप्लावयिष्यथाम् अप्लावयिष्यध्वम् अप्लावयिष्ये अप्लावयिष्यावहि अप्लावयिष्यामहि ततः अग्रे धातुः भवति सूत्रं पश्यामः चेत् स्रवति शृणोति द्रवति प्लवति प्लवति च्यवतीनां च्युङ् धातुः अस्ति अयमपि तत्र नाम भौवादिक एव इति चिन्तयामि च्युङ्गतौ तत्र सत्यं भौवादिकः एव अस्ति तत्र नाम तत्र तु ङित् वर्तते प्रकृते च तत्र च्यु इत्येतस्मात् णिचि वृद्धौ आयादेशे च सति तत्र च्यावि इति धातुः सिद्धः भवति च्यावि इत्येतस्य लटि परस्मैपदपक्षे च्यावयति च्यावयतः च्यावयन्ति च्यावयसि च्यावयथः च्यावयथः च्यावयामि च्यावयावः च्यावयामः आत्मनेपदपक्षे च्यावयते च्यावयेते च्यावयन्ते च्यावयसे च्यावयेथे च्यावयध्वे च्यावये च्यावयावहे च्यावयामहे लिटि परस्मैपदपक्षे च्यावयाञ्चकार च्यावयाञ्चक्रतुः च्यावयाञ्चक्रुः च्यावयाञ्चकर्थ च्यावयाञ्चक्रतुः च्यावयाञ्चक्र च्यावयाञ्चकार च्यावयाञ्चकर च्यावयाञ्चकृव च्यावयाञ्चकृम भूलिटि च्यावयां बभूव च्यावयां बभूवतुः च्यावयां बभूवुः च्यावयां बभूविथ च्यावयां बभूवथुः च्यावयां बभूव च्यावयां बभूव च्यावयां बभूविव च्यावयां बभूविम ततः असिलिटि च्यावयामास च्यावयामासतुः च्यावयामासुः च्यावयामासिथ च्यावयामासथुः च्यावयामास च्यावयामास च्यावयामासिव च्यावयामासिम आत्मनेपदपक्षे च्यावयाञ्चक्रे च्यावयाञ्चक्राते च्यावयाञ्चक्रिरे च्यावयाञ्चकृषे च्यावयाञ्चक्राथे च्यावयाञ्चकृध्वे च्यावयाञ्चक्रे च्यावयाञ्चकृवहे च्यावयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे च्यावयिता च्यावयितारौ च्यावयितारः च्यावयितासि च्यावयितास्थः च्यावयितास्थ च्यावयितास्मि च्यावयितास्वः च्यावयितास्मः आत्मनेपदपक्षे च्यावयिता च्यावयितारौ च्यावयितारः च्यावयितासे च्यावयितासाथे च्यावयिताध्वे च्यावयिताहे च्यावयितास्वहे च्यावयितास्महे दृटि परस्मैपदपक्षे च्यावयिष्यति च्यावयिष्यतः च्यावयिष्यन्ति च्यावयिष्यसि च्यावयिष्यथः च्यावयिष्यथः
च्यावयिष्यामि, च्यावयिष्यावः, च्यावयिष्यामः। आत्मनेपदपक्षे च्यावयिष्यते, च्यावयिष्येते, च्यावयिष्यन्ते, च्यावयिष्यसे, च्यावयिष्येथे, च्यावयिष्यध्वे, च्यावयिष्ये, च्यावयिष्यावहे, च्यावयिष्यामः। तथा लोटि परस्मैपदपक्षे च्यावयतु, च्यावयतात्, च्यावयतां, च्यावयन्तु, च्यावय, च्यावयतात्, च्यावयतं, च्यावयता, च्यावयानि, च्यावयाव, च्यावयाम। आत्मनेपदपक्षे च्यावयतां, च्यावयेतां, च्यावयन्तां, च्यावयस्व, च्यावयेथां, च्यावयध्वं, च्यावयै, च्यावयावहै, च्यावयामहि। ततः लङि परस्मैपदपक्षे अच्यावयत्, अच्यावयताम्, अच्यावयन्, अच्यावयः, अच्यावयतम्, अच्यावयत, अच्यावयन्, अच्यावयम्, अच्यावयाव, अच्यावयाम। आत्मनेपदपक्षे अच्यावयता, अच्यावयेताम्, अच्यावयन्त, अच्यावयथाः, अच्यावयेथाम्, अच्यावयध्वम्, अच्यावये, अच्यावयावहि, अच्यावयामहि। ततः विधिनिः परस्मैपदपक्षे च्यावयेत्, च्यावयेतां, च्यावयेयुः, च्यावयेः, च्यावयेतं, च्यावयेत, च्यावयेयं, च्यावयेव, च्यावयेम। आत्मनेपदपक्षे च्यावयेत, च्यावयेयातां, च्यावयेरन्, च्यावयेथाः, च्यावयेयाथां, च्यावयेध्वं, च्यावयेय, च्यावयेवहि, च्यावयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे च्याव्यात्, च्याव्यास्तां, च्याव्यासुः, च्याव्याः, च्याव्यास्तं, च्याव्यास्ता, च्याव्यासं, च्याव्यास्व, च्याव्यास्म। आत्मनेपदपक्षे च्यावयिषीष्ठ, च्यावयिषीयास्तां, च्यावयिषीरन्, च्यावयिषीष्ठाः, च्यावयिषीयास्तां, च्यावयिषीध्वं, च्यावयिषीय, च्यावयिषीवहि, च्यावयिषीमहि। ततः लुङि परस्मैपदपक्षे तत्र व्याख्यातररूपद्वयम् उक्तमस्ति। अचिच्यवत्, अचुच्यवत् इति रूपद्वयं भवति, एवं खलु। तत्र आम् स्रवति, शृणोति, द्रवति, प्रवति, प्लवति, च्यवतीनां वा इत्यनेन सूत्रेण इत्वपक्षे अचिच्यवत्, अचिच्यवताम्, अचिच्यवन्, अचिच्यवः, अचिच्यवतम्, अचिच्यवत, अचिच्यवम्, अचिच्यवाव, अचिच्यवाम। इत्वाभावपक्षे अचुच्यवत्, अचुच्यवताम्, अचुच्यवन्, अचुच्यवः, अचुच्यवतम्, अचुच्यवत, अचुच्यवम्, अचुच्यवाव, अचुच्यवाम। ततः आत्मनेपदे इत्वपक्षे अचिच्यवता, अचिच्यवेताम्, अचिच्यवन्त, अचिच्यवथाः, अचिच्यवेथाम्, अचिच्यवध्वम्, अचिच्यवे, अचिच्यवावहि, अचिच्यवामहि। उत्वपक्षे नाम इत्वाभावपक्षे अचुच्यवता, अचुच्यवेताम्, अचुच्यवन्त, अचुच्यवथाः, अचुच्यवेथाम्, अचुच्यवध्वम्, अचुच्यवे, अचुच्यवावहि, अचुच्यवामहि। लृङि परस्मैपदपक्षे अच्यावयिष्यत्, अच्यावयिष्यताम्, अच्यावयिष्यन्, अच्यावयिष्यः, अच्यावयिष्यतम्, अच्यावयिष्यत, अच्यावयिष्यम्, अच्यावयिष्याव, अच्यावयिष्याम। आत्मनेपदपक्षे अच्यावयिष्यत, अच्यावयिष्येताम्, अच्यावयिष्यन्त, अच्यावयिष्यथाः, अच्यावयिष्येथाम्, अच्यावयिष्यध्वम्, अच्यावयिष्ये, अच्यावयिष्यावहि, अच्यावयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। इति एतत् सूत्रस्य उदाहरणानि अत्र सम्पन्नानि भवन्ति। इदानीं क्वचित्तु सूत्रं पुरस्कृत्यापि विशेषं वक्ष्यति, क्वचित् धातुं पुरस्कृत्यापि अग्रे विशेषान् वक्ष्यति। तत्र तत्र क्वचित् पूर्वं नाम चुरादिगणे पठितान् विशेषान् कञ्चन धातुविशेषमादाय कथयिष्यति ग्रन्थकारः। तत्र पूर्वम् अस्माभिः शासु अनुशिष्टौ इति धातुः पठितः आसीत्, भवन्तः स्मरेयुः। आदादिकः सः धातुः। एकस्तु शासु इच्छायाम् इत्यपि अस्ति, शासु अनुशिष्टौ इत्यपि अस्ति। धातुद्वयमपि अदादिगणे अस्माभिः पठितं सुष्ठु। तत्र व्याख्याता कथयति, अथ शासु धातोः अशशासदित्यत्र आह।
अस्तु, लुङि विचारः क्रियमाणः अस्ति। वयं लुङ्यपि विचारं करिष्यामः। ततः पूर्वं प्रकृते णिचि सति लट आरभ्य आशीर्लिङ्गं यावत् रूपाणि कथयामः। तत्र णिचि शासि इति धातुः भवति। तत्र लटिपरस्मैपदपक्षे शासयति, शासयतः, शासयन्ति, शासयसि, शासयथः, शासयथ, शासयामि, शासयावः, शासयामः। आत्मनेपदपक्षे शासयते, शासयेते, शासयन्ते, शासयसे, शासयेथे, शासयध्वे, शासये, शासयावहे, शासयामहे। ततः लिटिपरस्मैपदपक्षे शासयांचकार, शासयांचक्रतुः, शासयांचक्रुः, शासयांचकर्थ, शासयांचक्रतुः, शासयांचक्र, शासयांचकार, शासयांचकर, शासयांचकृव, शासयांचकृम। ततः भुविलिटि शासयां बभूव, शासयां बभूवतुः, शासयां बभूवुः, शासयां बभूविथ, शासयां बभूवथुः, शासयां बभूव, शासयां बभूव, शासयां बभूविव, शासयां बभूविम। असिलिटि शासयामास, शासयामासतुः, शासयामासुः, शासयामासिथ, शासयामासथुः, शासयामास, शासयामास, शासयामासिव, शासयामासिम। ततः आत्मनेपदपक्षे शासयांचक्रे, शासयांचक्राते, शासयांचक्रिरे, शासयांचकृषे, शासयांचक्राथे, शासयांचकृध्वे, शासयांचक्रे, शासयांचकृपहे, शासयांचकृमहे। लुटिपरस्मैपदपक्षे शासयिता, शासयितारौ, शासयितारः, शासयितासि, शासयितास्थः, शासयितास्थ, शासयितास्मि, शासयितास्वः, शासयितास्मः। ततः आत्मनेपदपक्षे शासयिता, शासयितारौ, शासयितारः, शासयितासे, शासयितासाथे, शासयिताध्वे, शासयिताहे, शासयितास्वहे, शासयितास्महे। लृटिपरस्मैपदपक्षे शासयिष्यति, शासयिष्यतः, शासयिष्यन्ति, शासयिष्यसि, शासयिष्यथः, शासयिष्यथ, शासयिष्यामि, शासयिष्यावः, शासयिष्यामः। आत्मनेपदपक्षे शासयिष्यते, शासयिष्येते, शासयिष्यन्ते, शासयिष्यसे, शासयिष्येथे, शासयिष्यध्वे, शासयिष्ये, शासयिष्यावहे, शासयिष्यामहे। ततः लोटिपरस्मैपदपक्षे शासयतु, शासयतात्, शासयतां, शासयन्तु, शासय, शासयतात्, शासयतं, शासयत, शासयानि, शासयाव, शासयाम। आत्मनेपदपक्षे शासयतां, शासयेतां, शासयन्तां, शासयस्व, शासयेथां, शासयध्वं, शासयै, शासयावहै, शासयामहै। ततः लङि परस्मैपदपक्षे अशासयत्, अशासयताम्, अशासयन्, अशासयः, अशासयतम्, अशासयत, अशासयम्, अशासयाव, अशासयाम। आत्मनेपदपक्षे अशासयत, अशासयेताम्, अशासयन्त, अशासयथाः, अशासयेथाम्, अशासयध्वम्, अशासये, अशासयावहि, अशासयामहि। ततः लृङि विधिलिङि परस्मैपदपक्षे शासयेत्, शासयेतां, शासयेयुः, शासयेः, शासयेतं, शासयेत, शासयेयं, शासयेव, शासयेम। आत्मनेपदपक्षे शासयेत, शासयेयातां, शासयेरन्, शासयेथाः, शासयेयाथां, शासयेध्वं, शासयेय, शासयेवहि, शासयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे शास्यात्, शास्यास्तां, शास्यासुः, शास्याः, शास्यास्तं, शास्यास्त, शास्यासं, शास्यास्व, शास्यास्म। आत्मनेपदपक्षे शासयिषीष्ट, शासयिषीयास्तां, शासयिषीढ्वं, शासयिषीष्ठाः, शासयिषीयास्थां, नैव पुनः वदामि शासयिषीष्ट, शासयिषीयास्थां, शासयिषीरन्, शासयिषीष्ठाः, शासयिषीयास्थां, शासयिषीढ्वं, शासयिषीय, शासयिषीवहि, शासयिषीमहि। समीचीनं। ततः लुङि विशेषः उक्तः एव, व्याख्यात्र आरब्धः एव अस्ति। अथ शासुधातोः अशशासदित्यत्राः नाग्लोपि इति मूले पश्यन्तु।
नाग्लोपि शाश्रुदिताम् इति ह्रस्वनिषेधः इति भवन्तः एतत् सूत्रं स्मरेयुः। अस्माभिः इदं सूत्रं पूर्वं पठितमस्ति। अयं निषेधः तत्र अस्माभिः पूर्वं पठितः वर्तते। तत्र एवं लुक धातोः पठनसन्दर्भे णिचि अग्लोपि शास्तेः हृदिताञ्च उपधायाः ह्रस्वः न स्यात् चङ् परे णौ एवं खलु णौ चङ्ग्युपधायाः ह्रस्वः इति उच्यते खलु। तस्यायमपवादः अथवा निषेधः इति भावः। सूत्रं सुष्ठुतया पूर्वं पठितमस्ति चुरादौ। तत्र अतएव नाम अशशसत् इति अभविष्यत्। अन्यथा यदि नौचङ्ग्योपधायाः ह्रस्वः इत्यस्य प्रवृत्तिः अभविष्यत्, परन्तु उपधाः ह्रस्वः अत्र न भवति इति कृत्वा अशशासत्, यतोहि साक्षात् सूत्रे एव शासधातोः ग्रहणं कृतम् अस्ति। अतः कथं रूपाणि लटि परस्मैपदपक्षे अशशासत् अशशासताम् अशशासन्, अशशासः अशशासतम् अशशासत, अशशासम् अशशासाव अशशासाम आत्मनेपदपक्षे अशशासत अशशासेताम् अशशासन्त, अशशासथाः अशशासेथाम् अशशासध्वम्, अशशासे अशशासावहि अशशासामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनं। ततः लृङि परस्मैपदपक्षे अशासयिष्यत् अशासयिष्यताम् अशासयिष्यन्, अशासयिष्यः अशासयिष्यतम् अशासयिष्यत, अशासयिष्यम् अशासयिष्याव अशासयिष्याम इति आहत्य सर्वाणि अपि रूपाणि अत्र भवन्ति। अग्रे व्याख्याता कथयति अडुढौकत् इति। भवन्तः स्मरेयुः तत्र अस्माभिः भ्वादिगणे ढौकृ इति गत्यर्थकः धातुः पठितः आसीत्। एवं खलु ढौकते ढौकेते ढौकन्ते इत्यादीनि तत्र रूपाणि अपि पठितानि आसन्। सः च धातुः हृदित् एवं खलु। अतः प्रकृतसूत्रे नाम णौचङ्ग्युपधायाः ह्रस्वः इत्येतस्य निषेधपरके नाग्लोपि शास्रुदिताम् इत्येतस्मिन् सूत्रे हृदितां धातूनां विषये अपि कथितमस्ति। अतः हृदिताम् अपि अत्र ह्रस्वः न भवति इति भावः। क्व लुङि। अत एव उक्तवान् अडुढौकत् इति कथयति। ढौकृगतौ इत्येतस्य हृदित्वादिति भावः अत्र। अन्यथा अत्रापि ढौ इत्येतस्य ह्रस्वे सति अडुढुकत् इति अनिष्टं रूपं भवति स्म। अन्या प्रक्रिया पूर्ववदेव, नाम अविभवत् इत्यादिवदेव। एवं खलु इति लुङि विशेषः अस्ति। अतः वयम् आरम्भात् सर्वाणि रूपाणि वदामः। तत्र णिचि ढौकि इति धातुः भवति। तत्र लटि परस्मैपदपक्षे ढौकयति ढौकयतः ढौकयन्ति ढौकयसि ढौकयथः ढौकयथ ढौकयामि ढौकयावः ढौकयामः आत्मनेपदपक्षे ढौकयते ढौकयेते ढौकयन्ते ढौकयसे ढौकयेथे ढौकयध्वे ढौकये ढौकयावहे ढौकयामहे। लिटि परस्मैपदपक्षे ढौकयाञ्चकार ढौकयाञ्चक्रतुः ढौकयाञ्चक्रुः ढौकयाञ्चकर्थ ढौकयाञ्चक्रतुः ढौकयाञ्चक्र ढौकयाञ्चकार ढौकयाञ्चकृव ढौकयाञ्चकृम। भुविलिटि ढौकयां बभूव ढौकयां बभूवतुः ढौकयां बभूवुः ढौकयां बभूविथ ढौकयां बभूवथुः ढौकयां बभूव ढौकयां बभूव ढौकयां बभूविव ढौकयां बभूविम। असिलिटि ढौकयामास ढौकयामासतुः ढौकयामासुः ढौकयामासिथ ढौकयामासथुः ढौकयामास ढौकयामास ढौकयामासिव ढौकयामासिम। आत्मनेपदपक्षे ढौकयाञ्चक्रे ढौकयाञ्चक्राते ढौकयाञ्चक्रिरे ढौकयाञ्चकृषे ढौकयाञ्चक्राथे ढौकयाञ्चकृड्वे ढौकयाञ्चक्रे ढौकयाञ्चकृवहे ढौकयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे ढौकयिता ढौकयितारौ ढौकयितारः ढौकयितासि ढौकयितास्थः ढौकयितास्थ
ढौकयितास्मि ढौकयिता स्वः ढौकयिता स्मः आत्मनेपदपक्षे ढौकयिता ढौकयितारौ ढौकयितारः ढौकयितासे ढौकयितासा थे ढौकयिता द्वे ढौकयिता है ढौकयिता स्वहे ढौकयिता स्महे लृटि परस्मैपदपक्षे ढौकयिष्यति ढौकयिष्यतः ढौकयिष्यन्ति ढौकयिष्यसि ढौकयिष्यत्थः ढौकयिष्यथ ढौकयिष्यामि ढौकयिष्यावः ढौकयिष्यामः आत्मनेपदपक्षे ढौकयिष्यते ढौकयिष्येते ढौकयिष्यन्ते ढौकयिष्यसे ढौकयिष्येथे ढौकयिष्यद्वे ढौकयिष्ये ढौकयिष्यावहे ढौकयिष्यामहे लोटि परस्मैपदपक्षे ढौकयतु ढौकयतः नैव ढौकयतु ढौकयतात् ढौकयतां ढौकयन्तु ढौकय ढौकयतात् ढौकयतं ढौकयत ढौकयानि ढौकयाव ढौकयाम आत्मनेपदपक्षे ढौकयतां ढौकयेतां ढौकयन्तां ढौकयस्व ढौकयेथां ढौकयध्वं ढौकयै ढौकयावहै ढौकयामहि लङि परस्मैपदपक्षे अढौकयत् अढौकयताम् अढौकयन् अढौकयथाः अढौकयेथाम् अढौकयध्वं नैव अढौकयः अढौकयतम् अढौकयत अढौकयम् अढौकयाव अढौकयाम आत्मनेपदपक्षे अढौकयत अढौकयेताम् अढौकयन्त अढौकयथाः अढौकयेथाम् अढौकयध्वम् अढौकये अढौकयावहि अढौकयामहि इति परस्मैपदपक्षे ढौकयेत् ढौकयेतां ढौकयेयुः ढौकयेः ढौकयेतं ढौकयेत ढौकयेयं ढौकयेव ढौकयेम आत्मनेपदपक्षे ढौकयेत ढौकयेयातां ढौकयेरन् ढौकयेथाः ढौकयेयाथां ढौकयेध्वं ढौकयेय ढौकयेवहि ढौकयेमहि आश्रीलिङ्गे परस्मैपदपक्षे ढौक्याद् ढौक्यास्तां ढौक्यासुः ढौक्याः ढौक्यास्तं ढौक्यास्ता ढौक्यासं ढौक्यासो ढौक्यास्म आत्मनेपदपक्षे ढौकयीशीष्ट ढौकयीषीयास्तां ढौकयीषीरन् ढौकयीशीष्ठाः ढौकयीषीयास्थां ढौकयीषीढ्वं ढौकयीषीय ढौकयीषीवहि ढौकयीषीमहि तत्र ततः लुङि परस्मैपदपक्षे अडुढौकत् अडुढौकताम् अडुढौकन् अडुढौकः अडुढौकतम् अडुढौकत अडुढौकम् अडुढौकाव अडुढौकाम आत्मनेपदपक्षे अडुढौकत अडुढौकेताम् अडुढौकन्त अडुढौकतः अडुढौकेथाम् अडुढौकध्वम् अडुढौके अडुढौकावहि अडुढौकामहि ततः लृङि परस्मैपदपक्षे अढौकयिष्यत् अढौकयिष्यताम् अढौकयिष्यन् अढौकयिष्यः अढौकयिष्यतम् अढौकयिष्यत अढौकयिष्यम् अढौकयिष्याव अढौकयिष्याम आत्मनेपदपक्षे अढौकयिष्यत अढौकयिष्येताम् अढौकयिष्यन्त अढौकयिष्यथाः अढौकयिष्येथाम् अढौकयिष्यध्वम् अढौकयिष्ये अढौकयिष्यावहि अढौकयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति अग्रे प्रयोगः दृश्यते अचिचकासत् इति नाम तदेव हृदितः प्रकृते नाम ह्रस्वः न भवति नौचङ्ग्योपधाया ह्रस्वः कुतः नाग्लोपि शास्त्ररुदिनाम् इति सम्यक् तत्र लुङि विशेषं पठित्वैव सर्वाणि रूपाणि कथयामः कथयति अचिचकासदिति कथयति चकास्रदीप्तौ इति अयं धातुः पूर्वम् अस्माभिः पठितः वर्तते तत्र चुरादावेव नैव चकास्ति इत्यादीनि रूपाणि साधितानि आसन् खलु अतः अयं धातुः अदादिगणीयः अस्ति इति भाति चकास्ति यतः विकरणश्रवणं न जायमानमस्ति खलु अतः भाति अस्तु चकास्रिदीप्तौ ऊर्जित्वान् नोपधः ह्रस्वः इति भावः एवं खलु अग्रे कथयति चङ्परिणौ यदङ्गं तस्य योऽभ्यासः लघुपरः इति पक्षे संवत्त्वम् अभ्यासदीर्घश्चेति भावः एवं खलु तथा चेत् तदेव अचीचकासत् इति रूपं भवति यतोहि अस्माभिः णौचङ्ग्युपधाया ह्रस्वः इत्यत्र द्वेधा मतभेदेन द्वेधा अर्थः तत्र दृष्टः खलु नैव सन्वल्लघुनि चङ्परे न ग्लोपे णौचङ्ग्युपधाया ह्रस्व इत्येतस्य न सन्वल्लघुनि चङ्परे न ग्लोपे इति
तद् भ्वादिगणे कमेर्णिङ् इत्यत्र अचिकमत् इत्यादिरूपसाधनवेलायाम् अस्माभिः विस्तरेण पठितमासीत्, भवन्तः स्मरेयुः। अतः सन्वद्भावपक्षे तु इत्त्वं दीर्घादिकं सर्वं भवति, अचीचकासत् इति रूपमत्र सिद्धं भवति। कथयति मतान्तरे इत्युक्ते कथयति अङ्गं यत्र द्विरुच्यते इति मते चङ्परेणौ यल्लघु तत्परो योऽङ्गस्य अभ्यास इति मते चेत्यर्थः। इति अस्मिन् पक्षे सन्वद्भावः न भवति इति भावः। सन्वद्भावः न भवति चेत् अभ्यासस्य इत्त्वमपि न भवति, तस्य दीर्घो लघोः इत्यनेन दीर्घप्रवृत्तिरपि न भवति इति अत्र लुङि कश्चन विशेषः वर्तते। तदेव अत्रत्या पूर्णतया स्पष्टता तदेव तद् सन्वल्लघुनिचङ्परेण क्लोपे इत्येतस्य सूत्रस्य द्विधा व्याख्यानं लभ्यते। तद्विधा व्याख्यानं पुरस्कृत्य प्रकृतेपि कथं तत्र द्विविधं रूपं लभ्यते इत्येतस्य विषयस्यापि स्पष्टता भवति। तच्च पूर्वम् अस्माभिः पठितं वर्तते। कमेर्णिङ् इति भ्वादिगणे सविस्तरं पठितमासीत् इति भवन्तः स्मरेयुः। अस्तु, तत्र अग्रे नाम चकासरि इति खलु, चकासि इति भवति णिचि, चकासि इति भवति अस्य लटि परस्मैपदपक्षे। नाम चकासि इति णन्तः धातुः भवति, अत्र लटि परस्मैपदपक्षे चकासयति, चकासयतः, चकासयन्ति, चकासयसि, चकासयथः, चकासयथ, चकासयामि, चकासयावः, चकासयामः। आत्मनेपदपक्षे चकासयते, चकासयेते, चकासयन्ते, चकासयसे, चकासयेथे, चकासयध्वे, चकासये, चकासयावहे, चकासयामहे। ततः लीटि परस्मैपदपक्षे चकासयाञ्चकार, चकासयाञ्चक्रतुः, चकासयाञ्चक्रुः, चकासयाञ्चकर्थ, चकासयाञ्चक्रतुः, चकासयाञ्चकार, चकासयाञ्चक्र, चकासयाञ्चकार, चकासयाञ्चक्र, चकासयाञ्चकृव, चकासयाञ्चकृम, भूलिडि। चकासयां बभूव, चकासयां बभूवतुः, चकासयां बभूवुः, चकासयां बभूविथ, चकासयां बभूवथुः, चकासयां बभूव, चकासयां बभूव, चकासयां बभूविव, चकासयां बभूविम, असिलिटि। चकासयामास, चकासयामासतुः, चकासयामासुः, चकासयामासिथ, चकासयामासथुः, चकासयामास, चकासयामास, चकासयामासिव, चकासयामासिम, लिटि। चकासयाञ्चक्रे, चकासयाञ्चक्राते, चकासयाञ्चक्रिरे, चकासयाञ्चकृषे, चकासयाञ्चक्राथे, चकासयाञ्चकृड्वे, चकासयाञ्चक्रे, चकासयाञ्चकृवहे, चकासयाञ्चकृमहे। लुटि परस्मैपदपक्षे चकासयिता, चकासयितारौ, चकासयितारः, चकासयितासि, चकासयितास्थः, चकासयितास्थ, चकासयितास्मि, चकासयितास्वः, चकासयितास्मः। आत्मनेपदपक्षे चकासयिता, चकासयितारौ, चकासयितारः, चकासयितासे, चकासयितासाथे, चकासयिताद्वे, चकासयिताहे, चकासयितास्वहे, चकासयितास्महे। लृटि परस्मैपदपक्षे चकासयिष्यति, चकासयिष्यतः, चकासयिष्यन्ति, चकासयिष्यसि, चकासयिष्यथः, चकासयिष्यथ, चकासयिष्यामि, चकासयिष्यावः, चकासयिष्यामः। आत्मनेपदपक्षे चकासयिष्यते, चकासयिष्येते, चकासयिष्यन्ते, चकासयिष्यसे, चकासयिष्येथे, चकासयिष्यध्वे, चकासयिष्ये, चकासयिष्यावहे, चकासयिष्यावहि, चकासयिष्यावहे, चकासयिष्यामहे, एत्वमेव। लोटि परस्मैपदपक्षे चकासयतु, चकासयतात्, चकासयतां, चकासयन्तु, चकासय, चकासयतात्, चकासयतं, चकासयत, चकासयानि, चकासयाव, चकासयाम। आत्मनेपदपक्षे चकासयतां, चकासयेतां, चकासयन्तां, चकासयस्व, चकासयेथां, चकासयध्वं, चकासयै, चकासयावहि, चकासयामहि। ततः लङि परस्मैपदपक्षे अचकासयत्, अचकासयताम्, अचकासयन्, अचकासयः, अचकासयतम्, अचकासयत, अचकासयम्, अचकासयाव, अचकासयाम। आत्मनेपदपक्षे अचकासयता, अचकासयेताम्, अचकासयन्त, अचकासयथः, अचकासयेथाम्, अचकासयध्वम्, अचकासये, अचकासयावहि, अचकासयामहि। विधिलिङि परस्मैपदपक्षे चकासयेत्, चकासयेतां, चकासयेयुः, चकासयेः, चकासयेतं, चकासयेत, चकासयेयं, चकासयेव, चकासयेम। आत्मनेपदपक्षे चकासयेत, चकासयेयातां, चकासयेरन्, चकासयेथाः, चकासयेयाथां, चकासयेध्वं, चकासयेय, चकासयेवहि, चकासयेमहि।
ततः आशीलिङ्गे परस्मैपदपक्षे चकास्यात् चकास्यास्तां चकास्यासुः चकास्याः चकास्यास्तं चकास्यास्त चकास्यासं चकास्यास्व चकास्यास्मात्मनेपदपक्षे चकासयीषीष्ट चकासयीषीयास्तां चकासयीषीरन् चकासयीषीष्ठाः चकासयीषीयास्थां चकासयीषीढ्वं चकासयीषीय चकासयीषीवहि चकासयीषीमहि इति आशीलिङ्गिरूपाणि भवन्ति। ततः लुङि तदेव मतान्तरेण रूपद्वयं खलु लक्षितं। तत्र आदौ सन्वद्भावपक्षे दीर्घपक्षे सन्वद्भावत्वात् दीर्घपक्षे रूपाणि वदामः परस्मैपदे एव। अचीचकासत् अचीचकासताम् अचीचकासन् अचीचकासः अचीचकासतम् अचीचकासत अचीचकासम् अचीचकासाव अचीचकासाम। सन्वद्भावपक्षे अचचकासत् अचचकासतम् अचचकासताम् अचचकासन् अचचकासः अचचकासतम् अचचकासत अचचकासम् अचचकासाव अचचकासाम। इदानीम् आत्मनेपदे अपि वदामः। तत्र अचीचकासत अचीचकासेताम् अचीचकासन्त अचीचकासथाः अचीचकासेथाम् अचीचकासध्वम् अचीचकासे अचीचकासावहि नैव सत्यम् अचीचकासे अचीचकासावहि अचीचकासामहि। इदानीं सन्वद्भावपक्षे अचचकासत् अचचकासताम् अचचकासन् अचचकासः अचचकासतम् अचचकासत अचचकासम् अचचकासाव अचचकासाम इति इमानि रूपाणि अत्र भवन्ति। लृङि परस्मैपदपक्षे अचकासयिष्यत् अचकासयिष्यताम् अचकासयिष्यन् अचकासयिष्यः अचकासयिष्यतम् अचकासयिष्यत अचकासयिष्यम् अचकासयिष्याव अचकासयिष्याम। आत्मनेपदपक्षे अचकासयिष्यत अचकासयिष्येताम् अचकासयिष्यन्त अचकासयिष्यथाः अचकासयिष्येथाम् अचकासयिष्यध्वम् अचकासयिष्यम् अचकासयिष्ये अचकासयिष्यावहि अचकासयिष्यामहि। समीचीनम् इत्यस्ति। अग्रे कथयति अग्लोपीति मूले उक्तं खलु अग्लोपी इति सुब्धातुप्रकरणे उदाहरिष्यते इति। नाम इदानीं नाग्लोपि शास्त्रुताम् इत्यत्र तत्र शासधातोः उदाहरणं दृष्टं। रुदितां द्वित्राणि उदाहरणानि दृष्टानि। उदाहरणद्वयमेव अडूढौ कत् अचीचकासत् इति। अग्लोपित्वमपि तत्र अस्ति खलु। तत्र अस्ति उच्यमानं किम् अग्लोपी इति नाम मूले उच्यते खलु अग्लोपी इति सुप्रकरणे उदाहरिष्यते। अतः तदर्थम् अस्माभिः किञ्चित् प्रतीक्षणीयं भवति। व्याख्याता कथयति अग्लोपिनः उपधाहरस्य निषेधे मा भवान् ऊननत् इति उदाहृतं। पूर्वम् उदाहृतमस्ति इदं मा भवान् ऊननत् भवन्तः स्मरेयुः चुरादिगणे। अतितिरायत् इत्याद्युदाहरणान्तरं सुब्धातुनिरूपणे वक्ष्यते इत्यर्थः। नाम एतावता नोदाहृतमस्ति इति नास्ति, परन्तु अग्रे अपि उदाहरिष्यते। किम् अतितिरायत् इति। एवम् अधिदेवद्रायत् इत्यपि एकम् उदाहरणं तत्र सुब्धातुप्रकरणे उदाहरिष्यते। तस्य चर्चा यत्र भविष्यति तत्रैव वयं द्रक्ष्यामः। यतः ततः पूर्वं सुब्धातु सम्बद्धा काचित् व्यवस्था विशेषेण अस्माभिः ज्ञातव्या वर्तते। अतः तस्य चर्चा अग्रे एव भविष्यति। अग्रे एतन्नाग्लोपि इति सूत्रविषये सूत्रनिषेधः अत्र कश्चन उक्तः। सूत्रनिषेधप्रसङ्गः अत्र कश्चन उक्तः। इदानीम् अग्रे इतोपि कश्चन हेतुमण्णिचि विशेषः उच्यमानः वर्तते। तदर्थम् अग्रिमाः विचाराः अस्माभिः अत्र श्रोतव्याः वर्तन्ते। कथयति ननु चुरस्तेये इति धातुः अस्माभिः पठितः भवन्तः स्मरेयुः। चुरादिगणस्य प्रथमः एव नाम दशमः गणः यः अन्तिमश्च तस्य प्रथमः एव धातुः अयं स्तेयार्थकः चुर इति। अस्य सर्वाणि रूपाणि
अस्माभिः पूर्वं पठितानि वर्तन्ते सम्यक्। परन्तु तत्र यः णिच् विहितः अस्मात् सः तु स्वार्थिकः णिच्, स्वार्थे नाम धातोः अर्थे वस्तेया अर्थे एव भवति। प्रकृते तु प्रेरणार्थकः णिच् अस्ति, अतः प्रेरणार्थक णिचि सति नाम स्वार्थण्यन्तात् प्रेरणार्थकणिचि सति कीदृशं रूपं भवेत् इति जायते जिज्ञासा विचिकित्सा। तस्याः जिज्ञासायाः विचिकित्सायाः वा उपशमनम् अत्र भविष्यति। नूतना च काचित् विशिष्टा व्यवस्था अत्र अस्माभिः ज्ञाता भविष्यति। व्याख्याता कथयति ननु चुरस्तेये इत्यस्मात् स्वार्थे णिचि उपधागुणे चोरि इति रूपम्। एवं खलु, परन्तु अयं णिच् स्वार्थे इति समर्थनं केन? सत्यापभाषरूपेण इत्यादिना चूर्णचुरादिभ्यो णिच् इति उच्यते खलु तत्र। अस्तु, कथयति तस्माद्धेतुमण्णौ नाम हेतुमति च इत्यनेन णिचि का स्थितिः जायते? चोरि इ। कथयति णेर्लोपे सति अनिडादौ आर्धातुके परतः णेर्लोपः स्यात् नाम प्रथमः यः णिः वर्तते तस्य णेः लोपः अत्र भवति वा न वा? अतः तत्र अग्रे कथयति चोरि इत्येव हेतुमण्यन्तम्। णेर्णिटि इत्यनेन प्रथमस्य णेर्लोपे सति पुनरपि चोरि इत्येव खलु लभ्यते। कथयति तस्माल्लटि तिपिशपि गुणे अयादेशे चोरयति इत्येव रूपमिष्यते। नाम चौर्यं चोरकर्म करोति इत्येतस्मिन् अर्थे चोरयति इत्येव रूपं। चोरकर्म कारयति अथवा चौर्यकर्म कारयति इत्येतस्मिन् अर्थे अपि चोरयति इत्येव रूपम् अस्ति, इत्येव रूपम् अत्र इष्यते। समीचीनं। कथयति तन्नोपपद्यते, तस्य उपपत्तिः नास्ति, न भवेत् खलु तस्य सिद्धिः। कुतः? कथयति हेतुमण्णौ परे कस्यामवस्थायां? चोरि इ। तत्र इ इति हेतुमण्णिच् वर्तते। हेतुमण्णौ परे प्रथमस्य णेर्लोपं बाधित्वा किं तद्? णेर्णिटि। क्वा अस्ति? षष्ठाध्यायस्य चतुर्थपादस्य 51 सूत्रं वर्तते णेर्णिटि। परत्वात् वृद्धौ, वृद्धिः का? अचुण्यणिति। क्वा अस्ति? सप्तमाध्यायस्य द्वितीयपादस्य 15 सूत्रमस्ति। अतः परत्वम् अस्ति। परत्वात् वृद्धौ तर्हि का स्थितिः स्यात्? चोरै इ। आयादेशे चोराय इ। कथयति चोराय इ नाम तर्हि ण्यन्तः अत्र धातुः कः स्यात्? नाम हेतुमण्यन्तः धातुः अत्र कः स्यात्? चोरायि इति स्यात्। चोरायि इत्यस्मात् लटि चोराययति इत्यापत्तेः नाम एतादृशः प्रयोगः अत्र प्राप्यमाणः अस्ति। परन्तु अयं तु नापेक्षितः। अपेक्षितः यः सः तु चोरयति इत्येव, हेतुमण्यन्तोपि चोरयति इत्येव अपेक्षितः। कथयति इत्यतः आह ण्यन्ताण्णिचि, मूले पठनीयं। ण्यन्ताण्णिचि नाम चोरि एतस्मात् णिचि पूर्वविप्रतिषेधाद् अपवादत्वाद् वा वृद्धिं बाधित्वा णिलोपः इति। कथयति व्याख्याता ण्यन्ताण्णिचि वृद्धिं बाधित्वा णिलोप इत्यन्वयः। कुत इत्यतः आह पूर्वप्रतिषेधः ण्यल्लोपौ इयं ण्यणगुणवृद्धिदीर्घेभ्यः पूर्वप्रतिषेधेन इति वार्तिकमपि पूर्वं पठितमस्ति। इति वार्तिकेन इति भावः इति। अपवादत्वाद्वा इति। एवं खलु, अपवादत्वाद्वा एतत् सिद्ध्यति इति उच्यते। तत्र वृद्धिः णिलोपस्य अपवादः भवति इति। एवं खलु, सिद्धे सति आरभ्यमाणः विधिः अपवादः भवति इति खलु उच्यते। अतः द्विधः अत्र उच्यते। पूर्वप्रतिषेधस्तु तदेव वार्तिकसामर्थ्यात् भवत्येव। इदं च वार्तिकं पूर्वं पठितं वर्तते। ण्यल्लोपावियञणगुणवृद्धिदीर्घेभ्यः पूर्वप्रतिषेधेन। अत्र ण्यल्लोप पश्यन्तु, णि इत्यपि अस्ति, तस्मात् दीर्घेभ्यः ण्यल्लोपावियङ्गुणवृद्धिदीर्घेभ्यः पूर्वविप्रतिषेधेन, नाम अत्र पूर्वविप्रतिषेधेन णेर्लोपः एव भवति इति भावः। समीचीनं।
चोरयति इत्यस्ति। अस्तु, चुरधातोः सर्वेषु लकारेषु रूपाणि, किञ्च अग्रे कः विचारः अस्ति तं विचारञ्च वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते णिच् प्रकरणस्यास्य तृतीयः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।